श्री गणेशाय नमः। सर्वेषां स्वागतम्। अद्य वयं ज्योतिषविषये तस्य प्राथमिकतत्त्वानि अवगच्छामः। ज्योतिषं यदि अवगच्छामः तर्हि तस्य स्वरूपं प्रथमम् अवगन्तव्यं। किं ज्योतिषस्य स्वरूपं, किमर्थं ज्योतिषं, किं नाम ज्योतिषम् इत्यादि विषये अस्माभिः सम्यक् अवगन्तव्यमस्ति। द्युति प्रकाशः इत्यर्थे द्यौ प्रकाशे इति धातुतः निष्पन्नः अयं ज्योतिश्शब्दः। तत्र अर्षादिगणपठितत्वात् अच्प्रत्ययस्य योगात् ज्योतिषम् इति, शास्त्रशब्दस्य योगात् ज्योतिश्शास्त्रम् इति च शब्दद्वयं मिलति। समानार्थकः एषः शब्दः ज्योतिषम् अथवा ज्योतिश्शास्त्रम्। लोके सामान्यं ज्योतिषं फलविभागः इति, ज्योतिश्शास्त्रं तस्य गणितविभागः इति चिन्ता प्रचलति। किन्तु ज्योतिशब्दात् निष्पन्नशब्दत्वात् उभयोः अपि एकः एव अर्थः इति अस्माकम् अवगतिः आवश्यकी अस्ति। अतः ज्योतिषस्य भागद्वयं वक्तव्यं चेत्, आस्ट्रोनमि एस्ट्रोलजि इति वक्तव्यं चेत् शास्त्रदृष्ट्या भिन्नः प्रकारः अस्ति। तत् पूर्वम् अस्माभिः ज्योतिषस्य प्रयोजनं किम् इति अवगन्तव्यमस्ति। तदर्थम् आचार्यः लगधः 13 शतके क्रिस्तपूर्वे तत्र एवम् एकं पद्यं रचितवान्। वेदाहि यज्ञार्थम् अभिप्रवृत्ताः कालानुपूर्व्याः विहिताश्च यज्ञाः तस्मादिदं कालविधानशास्त्रं यो ज्योतिषं वेद स वेदयज्ञान्। वेदाः ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति 4 वेदाः। ते वेदाः यज्ञार्थं यज्ञनिमित्तम् अभिप्रवृत्ताः उक्ताः भवन्ति। वेदाः तेषां प्रवृत्तिः यज्ञकार्यार्थं भवन्ति इत्यर्थः। अतः एते यज्ञाः, यज्ञविशेषाः कालानुपूर्विकाः सन्ति, कालस्य आनुपूर्विकतया विहिताः भवन्ति। उत्तरायणकाले एषः यज्ञविशेषः, ततः अनन्तरम् एषः यज्ञविशेषः इति पौर्वापर्यरीत्या यज्ञानां विधानम् अस्ति। अतः लगधः वदति कालानुपूर्व्या विहिताश्च यज्ञाः इति। तस्मात् तेन कारणेन इदं कालविधानशास्त्रं ज्योतिषं यः वेद, कालविधानशास्त्रक अपरनाम्ना प्रसिद्धमिदं शास्त्रं ज्योतिषं यः जानाति सः वेदयज्ञान् वेद, वेदयज्ञान् सर्वान् अपि वेदानां यज्ञानां तत्त्वं यदस्ति तद् ज्ञातवान् भवति इति आचार्यस्य आशयः। इत्युक्ते अनेन पद्येन आचार्यः बहु कार्याणि वक्तुम् इष्टवान्। एतत्तु वेदतत्त्वार्थज्ञाननिमित्तं वेदाङ्गशास्त्रभूतं ज्योतिषं यः पठति सः सर्वमपि ज्ञातवान् भवति इत्येवम् एकं कार्यं। द्वितीयं, ज्योतिषं शास्त्रं कालविधानशास्त्रम् अस्ति, कालस्य संविधायकशास्त्रम् अस्ति इति प्रकटयितुमपि आचार्यः एतस्य पद्यस्य उपयोगं करोति। अतः बहु प्रसिद्धमिदं पद्यं यः ज्योतिषं जानाति सः सर्वमपि वेदार्थम् अवगन्तुं शक्नोति इति अस्मान् बोधयति।
तद् एतावत् प्रसिद्धं ज्योतिषशास्त्रम् अथवा ज्योतिषम् यदा अहं पूर्वमेव उक्तवान् उभयमपि एकमेव इति। यदि पूर्वप्रश्नः आसीत् एस्ट्रोनमी एस्ट्रोलॉजी इति द्विविधं कथनीयं चेत् तत्र आचार्यस्य अयम् अभिप्रायः अस्ति प्रमाणफलभेदेन द्विविधं च भवेदिदं प्रमाणं गणितस्कन्धः इत्यादि। तत्र अयमाशयः ज्योतिषशास्त्रस्य भागद्वयम् अस्ति फलभागः प्रमाणभागः इति। फलभागस्य इदानीं लोके एस्ट्रोलॉजी इति कथनम् अस्ति तदेव शुद्धमस्ति। ज्योतिषं फलभागः इति लोके यद् कथ्यमानमस्ति तद् अशुद्धमस्ति। एवमेव तत्र प्रमाणभागः इति कथ्यमानः स एव एस्ट्रोनमी इति कथनीयमस्ति आङ्ग्लभाषायाम्। अन्यथा ज्योतिषशास्त्रम् इति कथनं तत्र अशुद्धमस्ति। कारणं ज्योतिषशास्त्रं प्रमाणफलभेदद्वयस्यापि मिलित्वा एकसंज्ञा अस्ति। तदेव ज्योतिषमपि तदेव ज्योतिषशास्त्रमपि तदेव एतत् अस्माभिः अवगन्तव्यम्। एवं द्विविधं ज्योतिषशास्त्रं त्रिस्कन्धभिन्नं भवति। स्कन्धत्रयात्मकं ज्योतिषशास्त्रं भवति। तदेव तस्य अपरं वैशिष्ट्यं। स्कन्धत्रयं वर्तते ज्योतिषस्य गणितं संहिता होरा चेति स्कन्धत्रयं मदम् इति प्रामाणिकं वाक्यं। गणितस्कन्धः संहितास्कन्धः होरास्कन्धः इति स्कन्धत्रयं वर्तते ज्योतिषस्य। तत्र गणितस्कन्धस्यापि अङ्गद्वयं संहिता होरास्कन्धयोः अपि 4 अङ्गानि। एवं वेदाङ्गेषु षडङ्गभूतेषु वेदाङ्गेषु प्रधानभूतम् अङ्गं ज्योतिषं नेत्रस्थानीयं तदेव ज्योतिषं वेदवत् षडङ्गयुक्तं वर्तते इति अस्य आशयः। वेदस्यापि 6 अङ्गानि सन्ति वेदाङ्गभूतस्य ज्योतिषस्यापि 6 अङ्गानि सन्ति। अङ्गी इव अङ्गस्यापि षडङ्गत्वम् इति अङ्ग अङ्गिनोः समानत्वम् अभेदत्वम् एकत्वम्। अतः वेदवदेव प्रमाणभूतं वर्तते वस्तुतः वेदाङ्गभूतं ज्योतिषम् इति अस्माभिः अवगन्तुं शक्यते। तत्र गणितस्कन्धस्य अङ्गद्वयं वर्तते गोलः गणितम् इति। निमित्तम् इति एकम् अङ्गं संहितास्कन्धस्य अवयवरूपेण अस्ति। तदेव होराशास्त्रेपि अवयवः भवति। तत्र होरास्कन्धस्य स्वतः जातकं प्रश्नः मुहूर्तः इति अङ्गत्रयमपि अस्ति। एवं गोलः गणितं निमित्तं जातकं प्रश्नः मुहूर्तः इति 6 अङ्गानि ज्योतिषस्य भवन्ति इति अस्माभिः अवगन्तव्यमस्ति। तत्र गोले किं भवति इति अत्र उच्यते। गोले तत्र गोलस्य गणितक्रियाः भवन्ति। गोलं नाम किमस्ति तत्सर्वं पारिभाषिकसंज्ञमस्ति। सर्वतो वृत्तः गोलः इति तत्र परिभाषा। सर्वतो वृत्तः गोलः। यत्र वयं तिष्ठामः तत्र सर्वत्र वृत्तपरिकल्पनं कुर्मश्चेत् वयम् एकस्य गोलस्य अन्तः भवामः। तदेव तस्य वैशिष्ट्यम्। एवं अन्तरिक्षव्यवस्थितिः दूरम् इत्यादि भिन्नभिन्नकार्याणि गोलगणिते अन्तर्भवन्ति। तत्र गणिते सिद्धान्तः तन्त्रं करणम् इति पुनः त्रैविध्यमस्ति। सिद्धान्तः तत्र गणिते सामान्यतः किं भवति? अङ्कगणितं भवति, बीजगणितं भवति, पाणिनिगणितं भवति, चतुष्क्रियाः भवन्ति, राजमुद्रादिमानानि भवन्ति। राजमुद्रादिमानम् इत्युक्ते यदा वयं मातृभाषायां वदामः अळव तूकम् इत्यादि सर्वं यदा तत्र किमपि द्रव्यं परिमाणं करणीयं द्रव्यस्य परिमाणं ज्ञातव्यं चेत् तत्र एकः क्रमः इत्यादि। वराडिकानां दशकद्वयं यद् सा कागिनी इत्यादि यद् अस्ति तत्र गुञ्जाफलसमानता इति सर्वं वयं श्रुतवन्तः। तत्र एतस्य गणितस्य प्रयोगः तदेव गणितं पुनः सिद्धान्तः तन्त्र
किमर्थम् इत्युक्ते तद् ग्रहगणितविषये अधिकतया प्राधान्यं भवति। सिद्धान्तग्रन्थे सामान्यं किं भवति? कल्पादारभ्य अभीष्टदिनपर्यन्तं विद्यमानदिनेषु ग्रहाणां स्पष्टगतिविगतिः अवगन्तुं या पद्धतिः अस्ति सा पद्धतिः सिद्धान्तग्रन्थे भवति। कल्पादिगणितं सिद्धान्तः इत्युच्यते। तन्त्रः नाम किमस्ति? कल्यादिगणितं तन्त्रः। कलियुगस्य आरम्भः भवति। कलियुग आरम्भदिने गणितप्रक्रियायाः आकाशगोळानां स्फुटगति विगति आदि गणितप्रक्रियायाः आवश्यकानि वस्तूनि मध्यमादिकम् इत्यादि भवति। ग्रहकारकम् इत्यादि सर्वं भारकं राशिभारकम् इत्यादि भिन्न भिन्न ध्रुवम् इत्यादि सामग्रीः भवति। तत्र तेषां युगारम्भादारभ्य अभीष्टदिनपर्यन्तं विद्यमानेषु ग्रहाणां स्पष्टगतिविगतिः अवगन्तुं या पद्धतिः तन्त्रम् इति वदति। तत्र सिद्धान्तग्रन्थेषु बहु उदाहरणानि सन्ति, तन्त्रग्रन्थेषु अपि अस्ति। एवम् इदानीं पश्यतु, तृतीयं करणम् इति। करणं नाम किमस्ति? वस्तुतः करणादि गणितपद्धतिः तत्र उच्यते। अभीष्टम् एकं दिनं प्रकल्प्य तद्दिने सूर्योदयमध्ये ग्रहाणां सर्वविध स्फुटगणना विषयं सर्वं तत्र उच्यते। तदेव करणग्रन्थस्य वैशिष्ट्यं। करणग्रन्थेषु इदानीं केरळे किमस्ति? केरळे शुद्धदृग्गणितम् इति एकः करणग्रन्थः अस्ति। विद्यमानेषु नूतनः ग्रन्थः 1947 ऑगस्ट 15 दिनाङ्के इत्युक्ते भारतस्य स्वातन्त्र्यदिन निमित्तीकृत्य गणितक्रियाः कृताः सन्ति। ततः अग्रे कथं गणितं करणीयम् इति तत्र करणग्रन्थे उच्यते। तस्मिन् काले अन्यान्यपि करणग्रन्थानि आसन्। मुदुमनसौम्यादि महाशयः, वडेश्वर परमेश्वर इत्यादि गणितग्रन्थाः तेषां बहुविधाः सन्ति। तत्र गणितनिर्णयः इति पुलियूर् पुरुषोत्तमन् नम्बूदिरी तस्य ग्रन्थः अस्ति। ततोपि गणितप्रकाशिका इति पोद्वाल् महाशयस्य अपरः ग्रन्थः अस्ति। एवं भिन्नभिन्नग्रन्थाः सन्ति। केरळे अधुना प्रमाणिकतया शुद्धदृग्गणितम् इति ग्रन्थम् उपयुज्य कार्यं साधयति। करणग्रन्थः सः। तन्त्रग्रन्थः इत्युक्ते केरळे बहुप्रसिद्धतन्त्रग्रन्थः अस्ति आर्यभटीयम् इति। आर्यभटस्य नाम्ना केरलीयः आर्यभटः इति बहूनाम् अस्माकं विचारः एव अस्ति। अतः आर्यभटीयग्रन्थः तत्र तन्त्रग्रन्थस्य उदाहरणं। सिद्धान्तग्रन्थस्य बहु ग्रन्थाः सन्ति, किन्तु प्राचीनाः पञ्चसिद्धान्ताः प्रसिद्धाः। सौर्यग्रन्थः, वासिष्ठग्रन्थः, रौमशग्रन्थः, पौरुषग्रन्थः इत्यादि पञ्चसिद्धान्ताः बहु प्रसिद्धाः। आर्षग्रन्थाः भवन्ति। तदनन्तरमपि सिद्धान्तग्रन्थाः सन्ति। 14 शतके तत्र सिद्धान्तशिरोमणीकारः भास्करः द्वितीयः सिद्धान्तशिरोमणी नाम ग्रन्थं रचितवान् अस्ति। अतः तदपि सिद्धान्तग्रन्थः एव। श्रीपति इत्यादि अन्ये आचार्याः अपि सिद्धान्तग्रन्थान् रचितवन्तः सन्ति। एवं सिद्धान्तः, तन्त्रं, करणम् इति गणितस्य अङ्गत्रयं वर्तते। इदानीं संहिता इत्युक्ते किमस्ति? तत् कार्त्स्नोपनयनं संकीर्त्यते संहिता इति प्रमाणम्। सम्पूर्णज्योतिषशास्त्रविषयान् एकत्रीकृत्य पश्यामश्चेत् तस्य नाम संहिता इति। ततः गणितपद्धतिः भिन्ना कृता, फलपद्धतिः भिन्ना कृता। गणितविषयाः फलविषयाः अवशिष्टं सर्वम् इदानीं संहितायाम् अस्ति। संहितायाः अङ्गमस्ति निमित्तं। निमित्तम् अत्र संहिताङ्गस्य निमित्तस्य लक्षणम् इत्यर्थः इति आचार्यः। लक्षणं, खड्गलक्षणं, भूकम्पलक्षणम् इत्यादि निमित्तं तत्र खड्गनिमित्तं, भूकम्पनिमित्तम् इत्यादि नाम। अन्यथा केवलं होराशास्त्रस्य अङ्गस्य निमित्तस्य वस्तु
वस्तुतः किमस्ति नाम शकुनं शाकुनम् इति यदि कथ्यमानमस्ति तदेव होराङ्गस्य निमित्तम् इति संहिताङ्गस्य निमित्तम् इति लक्षणम् इत्यर्थे अस्ति इति अस्माभिः अवगन्तव्यमस्ति। अतः अत्र भूकम्प प्रवर्षण खड्ग प्रकृति इत्यादि भिन्न भिन्न विषयाः परिवेशः इन्द्रचापः इत्यादि विषयाः तत्र उक्ताः सन्ति। संहिताग्रन्थेषु अधिप्रसिद्धः ग्रन्थः अस्ति वाराही संहिता बृहत्संहिता। बृहत्संहिता इति तस्य नाम। तत्र बहुविध आधुनिकशास्त्रतत्त्वानि अन्तर्भूतानि सन्ति। तद् विषये अन्यस्मिन् समये वयं वर्गं चालयामः। इदानीं तत्र होरास्कन्धः कीदृशः भवति इति पश्यामः। तत्र निमित्तं जातकं प्रश्नः मुहूर्तः इति 4 अङ्गानि। तत्र निमित्तं नाम किमस्ति इति शाकुनम् इति मया उक्तमस्ति। अवशिष्टं किमस्ति जन्मसमयम् आधारीकृत्य तत्र जातकनिर्माणं प्रचलति। यः कोऽपि यस्मिन् कस्मिन्नपि दिने जन्म प्राप्नोति चेत् तस्मिन् समये तं परितः विद्यमान अन्तरिक्षव्यवस्था ग्रहादीनां स्थानम् एतत् सर्वमेव वस्तुतः जातकम् इति कथनेन अस्माभिः अवगन्तव्यम्। जातकस्य अपरमेकं वैशिष्ट्यमपि अस्ति। एतस्य एतस्मिन् अखण्डप्रपञ्चे एकैकस्यापि स्थानं कुत्र अस्ति इति अस्मान् बोधयति जातकम्। इत्युक्ते मम जातकम् इत्युक्ते एतस्मिन् प्रपञ्चे मम स्थानं कुत्र इति एक्स् एक्सिस् वै एक्सिस् सेट् एक्सिस् इति त्रयम् उपयुज्य वयं गणिते यदा स्थाननिर्णयं कुर्मः तद्वदेव ज्योतिषे अपि देशः कालः दिक् इति त्रयम् उपयुज्य अस्माकं जातकं कुर्मः। जातकम् इत्युक्ते तर्हि प्रपञ्चे अस्माकं स्थानम् इत्यर्थः भवति। एवं प्रश्नः भवति। प्रश्नः इत्युक्ते जातकस्य किं प्रयोजनमिति प्रथमम् अवगन्तव्यं। तदा एव प्रश्नस्य प्रसक्तिम् अवगन्तुं शक्यते। जातकस्य प्रयोजनं किमस्ति? जातकस्य प्रयोजनं कर्मार्जितं पूर्वभवे सदादि यत् तस्य पत्नीं समभिप्रेरयति। पूर्वजन्मनि अस्माभिः कृतकर्मणां सदा असत् सदसत् कर्मणां सञ्चितं फलं यदस्ति तस्य परिपाकं प्रदर्शयति यद् शास्त्रं तद् जातकशास्त्रम् अथवा होराशास्त्रम् अथवा फलशास्त्रम्। पूर्वजन्म कर्मार्जित फलस्य परिपाक प्रदर्शकं शास्त्रम् इति वदति। तत्र किमस्ति? यदा जननपर्यन्तं विद्यमान कर्मणां कर्मफलं जातकं प्रदर्शयति, किन्तु जननानन्तरम् इदानीम् 18 वर्षाणि 19 वर्षाणि 20 वर्षाणि इदानीं भवतां मम तु 50 वर्षाणि बहुविधकर्माणि वयं कृतवन्तः। तस्य फलं कुत्र कथं तद् ज्ञापयितुमेव वस्तुतः प्रश्नः इति विभागः। जननानन्तरम् अद्यपर्यन्तं प्रश्नकरणपर्यन्तं यानि कर्माणि कृतानि सत्कर्माणि असत्कर्माणि सदसत्कर्माणि तेषां परिपाकः कीदृशः तस्य अनुभवकालः कीदृशः कुत्र कदा कथम् इत्यादि सर्वं प्रदर्शयति। तदेव प्रश्नशास्त्रस्य वैशिष्ट्यं। मुहूर्तशास्त्रं पुनः सर्वप्रसिद्धं। किं मुहूर्तशास्त्रम् इत्युक्ते कर्मणां शुभाशुभकालः मुहूर्तः। मुहूर्तो घटिकाद्वयम् इत्यादि भिन्नपारिभाषिकसंज्ञाः सन्ति। किन्तु अस्माकं ज्ञानम् अत्रैव अस्ति। अत्रैव अस्माकं श्रद्धा अस्ति। शुभाशुभकर्मणां कालः मुहूर्तः इति। एवं शास्त्रस्य स्वरूपम् एवम् अस्ति। त्रिस्कन्धभिन्नं ज्योतिषशास्त्रं षडङ्गयुक्तं भवति। षडङ्गानामपि प्रयोजनम् एवम् अस्ति इति अस्माभिः अवगन्तव्यमस्ति। इदानीं ज्योतिषशास्त्रस्य विषयः कः भवति इति अस्माकं जिज्ञासा। ज्योतिषशास्त्रस्वरूपम् एवम् अस्ति, तर्हि तस्य विषयः कः? तत्र प्रधानतया
राशयः राशिः इति एकः विषयः, ग्रहः इति अपरः विषयः, नक्षत्राणि इति अन्यविषयः। एवं बेसिक् एतत्त्रयमेव अस्ति, राशि ग्रह नक्षत्राणि। राशयः इत्युक्ते कति राशयः भवन्ति? अत्र राशिः इत्युक्ते किमस्ति एतत् उभयम् अस्माभिः ज्ञातव्यं। राशिः इत्युक्ते शब्दस्य अर्थः समूहः। समूहः केषां समूहः? नक्षत्राणां समूहः। आकाशे विद्यमाननक्षत्राणि तेषाम् एक नियतबिन्दुं परिकल्प्य वयं पश्यामः, एकविशिष्टं स्वरूपं तत्र मनसि कर्तुं शक्नुमः। तदाधारेण वयं राशिनाम दद्मः। इदानीम् अस्मान् परितः एकं वृत्तं कुर्मः, तस्य 6,300 भागाः भवन्ति। तद् कालानुसारं तस्य विभागं कुर्मः चेत्, कालानुसारं नाम कः अर्थः? इदानीं बहुकालम् अस्माकं सूर्यस्य अभिमुखं वयं तिष्ठामः, अस्माकं छाया एकस्मिन् पार्श्वे भवति, दक्षिणपार्श्वे भवति। बहुकालं किं भवति? उत्तरपार्श्वे भवति। एवं वयं पश्यामश्चेत् कालं प्रधानतया द्विविधमस्ति इति ज्ञातुं शक्नुमः। सूर्यस्य उत्तरगतिः, सूर्यस्य दक्षिणगतिः, उत्तरायणं दक्षिणायनम् इति। एवं मासद्वयं वृष्टिः भवति, मासद्वयं शैत्यं भवति, मासद्वयम् अत्युष्णं भवति, मासद्वयं सामान्यकालः भवति। एवं षड्भेदाः तत्र भवन्ति। तदेव कदाचित् एवमपि सर्वं वयं पश्यामश्चेत् अस्माकम् अनुभवः भवति, एकैकस्मिन् समये सूर्यस्य सञ्चारसमये प्रकृतिमध्ये भेदाः भवन्ति। तद् 12 भेदाः सन्ति इति कल्पयति। अतः वयं वदामः, अस्मान् परितः विद्यमान एक पूर्णवृत्तस्य 12धा विभज्य वयं 12 राशयः इति कल्पनं कुर्मः। एतद् अस्माकं कल्पना। 12 राशयः इदानीम् अत्र वयं द्रष्टुं शक्नुमः। अत्र अस्माकं जातके एतादृशराशिं द्रष्टुं न शक्नुमः। एतत्तु वृत्ताकारमस्ति। वृत्ताकारस्य गणना सुलभा नास्ति। गोलीयगणना चतुरस्रगणनापेक्षया कठिना अस्ति। अतः वयं किं कृतवन्तः इत्युक्ते एतत् चतुरं कृतवन्तः। कथं चतुरं कृतवन्तः? एवं चतुरं कृतवन्तः। वृत्तपरिधि मध्ये बिन्दुचतुष्टयं स्वीकृत्य वयम् एक चतुरस्रं निर्मितवन्तः। एवं कृतवन्तः। मध्ये तत्र इदानीं वयं पश्यामः, अस्माकं जातके यद् विद्यमानमस्ति तद् राशिचक्रम् अत्र द्रष्टुं शक्नुमः। यदा वृत्ताकारयुक्तराशिचक्रस्य अस्माकं प्रयोजनाय चतुरस्राकारकराशिचक्रं प्रति परिणामं कृतवन्तः। परिणामे एषः अपि शास्त्रभेदः नास्ति इति द्रष्टुं वयं शक्नुमः। मध्यबिन्दुमध्ये 63 भागात्मकं भवति। एतस्य चतुरस्रस्यापि 63 भागात्मकं परिमाणं भवति। अतः परिमाणभेदः न भवति। अतः 12धा विभज्य वयं पश्यामश्चेत् एकराशिपरिमाणं 30 भागात्मकं भवति। तदेव तत्र एवं 12 राशयः भवन्ति। एतदेव आचार्यवराहमिहिरः अस्मान् बोधयति स्वकीये बृहज्जातके। किं मेषाश्वि प्रथमा नवर्क्षचरण चक्रस्थिता राशयो। मेषाश्वि प्रथमा अस्माकम् अनन्तब्रह्माण्डे कुत्रापि एकं स्थानं प्रथमं द्रष्टव्यं, ततः एव अग्रे वक्तुं शक्यते। अतः कुत्र अस्माकं स्थानकल्पनं? यदा युगारम्भसन्दर्भे सृष्ट्यारम्भे नवग्रहाः अपि एकत्र आसन्, तत्तु मीनमेषसन्धौ आसीत्। अतः मेषतः युगस्य सृष्टेः आरम्भः इति कृत्वा मेष प्रथमः राशिः इति कल्पना।
नक्षत्रं वर्तते अश्विनी नक्षत्रं प्रथमं नक्षत्रम् इति तदर्थम् अस्माकं कल्पनमस्ति अतः मेष अश्विनी प्रथमा तस्य परिमाणं कियदस्ति नववृक्षचरण नवनक्षत्रपादा एकनक्षत्रपादं नाम 15 नाडिका एवम् आहत्य पादचतुष्टयम् एकस्य नक्षत्रस्य 6 नाडिका तादृशं नवनक्षत्रपादाः इत्युक्ते किं भवति एकनक्षत्रं 13 भागाः 20 कला एवं नक्षत्रद्वयम् 8 पादाः एकपादमपि 9 पादाः एवं अश्विनी भरणी कृत्तिकायाः पादम् इति नववृक्षपादं योजयित्वा 30 भागात्मकः भवति एकः राशिः इति अस्माकम् अवगमनं तत्र अस्माकम् एकः विशेषः अपि अस्ति किम् एवं अश्विनी भरणी कृत्तिका नक्षत्रस्य एक चित्रकार भावनया योजनां कुर्मः तर्हि एकस्य मेषस्य अजस्य स्वरूपं द्रष्टुं शक्नुमः एवमेव कृत्तिका अवशिष्टपादत्रयं रोहिणी मृगशिरा अर्धम् एवं योजयामश्चेत् एक वृषभस्य स्वरूपं द्रष्टुं शक्नुमः नक्षत्राणां योजनेन एवं तस्य वृषभः इति नाम एवमेव 12 राशीनामपि अस्माकं कल्पनमस्ति मेषः वृषभः मिथुनं कर्किः सिंहः कन्या तुला वृश्चिकः धनुः मकरः कुम्भः मीनः इति 12 राशयः भवन्ति एवं 12 राशीनां मध्ये नवग्रहाणाम् आधिपत्यमस्ति किन्तु आचार्यवराहमिहिरः नवग्रहेषु भेदान् कल्पयति नवग्रहाः के भवन्ति सूर्यः चन्द्रः कुजः बुधः गुरुः शुक्रः शनिः राहुः केतुः तत्र सूर्यः अग्निमयग्रहः चन्द्रः जलमयग्रहः उभयमपि पृथक् अवशिष्टं कुजतः शनिपर्यन्तं 5 ग्रहाः तेषां नाम 5 ताराग्रहाः अवशिष्टं राहुः केतुः तत्तु मूर्तग्रहौ न अमूर्तग्रहौ तामसिकौ अतः तेषां नाम किमस्ति तेषां व्यक्तिमूर्तत्वं नास्ति स्थानमात्रमस्ति अतः नवग्रहेषु सत्सु ग्रह राश्याधिपत्ये तेषाम् आधिपत्यं न कल्पितं तमोग्रह कथना तमोग्रहौ इति कथ्यमानः अतः इदानीं किं पश्यामः एकैकस्य राशेः अपि एकैकः अधिपः इति कल्पितः अस्ति मेषराशि अधिपः कुजः अग्रे शुक्रः वृषभराशेः बुधः मिथुनराशेः चन्द्रः कर्किराशेः रविः सिंहराशेः बुधः तत्र कन्याराशेः तुलाराशेः शुक्रः वृश्चिकराशेः कुजः अग्रे धनुराशेः धनुषः गुरुः मकरस्य मन्दः कुम्भस्य मन्दः मीनस्य गुरुः इति ग्रहाणां परिकल्पनं कृतम् अत्र चिन्तनीयमस्ति अस्माकं विचारानुसारम् अत्र 6 राशयः सौरराशयः 6 राशयः चान्द्रराशयः इत्यपि कथ्यमानः तत्र एकः प्रसिद्धः कथा अस्ति सूर्यः चन्द्रः च राजानौ एकः पुरुषग्रहः एकः स्त्रीग्रहः अतः राजा सूर्यः राज्ञी चन्द्रः इति विचारः तत्र बुधः कुमारः तत्र किं भवति सूर्यः राजा स्वपुत्राय अथवा कुमाराय एकं क्षेत्रं ददाति चन्द्रः अपि बुधस्य एकं क्षेत्रं ददाति तत् समीपे एव अपरमेकं क्षेत्रं सूर्यः नर्मसजीवाय ददाति कुमारस्य नर्मसजीवः विदूषकाय ददाति ततः अग्रे सैन्याधिपस्य एकं गृहं ददाति ततः अग्रे राजगुरोः गृहं ददाति ततः अग्रे भृत्यस्य गृहं ददाति एवमेव समानतया
चन्द्रः अपि ददाति इति एक काल्पनिककथा अस्ति, वस्तुस्थितिः कास्ति। एतादृश ग्रह राशि आधिपत्यकल्पनस्य अन्तःसारः किं, तस्य आधारः कः, तस्य शास्त्रत्वं किम्, एतद् अवगन्तव्यं चेत् किञ्चित् अस्माभिः गणितशास्त्रम् अवगन्तव्यं। किं नाम तत्र शास्त्रम्? अस्माकं ग्रहाणां भ्रमणपथं कथमस्ति? सौरयूथम् इति कथ्यमानम् एकं कार्यमस्ति, तस्य व्यवस्था कथमस्ति, तस्य क्रमः कः, कक्ष्याक्रमः कीदृशः, तदस्माभिः अवगन्तव्यम्। अत्र भवन्तः मोडर्न् सैन्स् एन्शियण्ट् इण्डियन् ज्योतिषम् एतद् भिद्यते वा न वा इति स्वयम् अवगन्तुं शक्यते, कुत्रापि भेदः अस्ति वा। इदानीम् अत्र भवन्तः द्रष्टुं शक्नुवन्ति किमस्ति कक्ष्याक्रमः इति, तस्य नाम दत्तमस्ति। आर्यभटः वदति सूर्यसिद्धान्तम् अनुसृत्य यः ग्रन्थरचनां कृतवान्, केचन वदन्ति ब्रह्म सिद्धान्तम् अधिकृत्य इति, वस्तुतः तद् नास्ति। सूर्यसिद्धान्त अनुयायी अस्ति आर्यभटः। आर्यभटः एकां कारिकां वदति, भानाम् अथ शनैश्चरः सुरगुरु भौम अर्क शुक्र बुध चन्द्र तेषाम् अधः भूमिः मेदीभूता घनध्यस्था इति तत्र आर्यभटीये तत्र उच्यते। कथमस्ति? आद्यम् उपरि अत्यन्तोपरि नक्षत्रमण्डलं वर्तते, नक्षत्रमण्डलस्य अधः शनैश्चरमण्डलं, शनैश्चरस्य कक्ष्या भ्रमणपथं, तस्य अधः किमस्ति? गुरोः भ्रमणपथं, तस्य अधः तस्मादधः कुजः, कुजस्य भ्रमणपथं, तस्मादधः किमस्ति? रविः अस्ति, ततः अधः शुक्रः, ततः बुधः, ततः चन्द्रः, अत्यन्त अधः वयं भूमिः। अवगतं वा? इदानीम् एतस्य सारांशः कः अस्ति वस्तुतः? यदि वयं भूमितः उपरि पश्यामः, आकाशं पश्यामः, साक्षात् अस्माकं समीपे किं पश्यामः? भूमितः पश्यामश्चेत् भूमिं परितः भ्रमन् चन्द्रः भवति, अतः चन्द्रः समीपे अस्ति, चन्द्रात् ऊर्ध्वं बुधः अस्ति, बुधात् ऊर्ध्वं शुक्रः भवति, शुक्रात् ऊर्ध्वं सूर्यः भवति। एतद् विपरीतं पश्यतु, अत्र शुक्रः भवति, अत्र बुधः भवति, अत्र भूमिः भवति चेत् मोडर्न् सौरयूथमेव, आधुनिकशास्त्रे सौरयूथमेव, भेदः नास्ति। कथने भेदः कथम्? अस्मान् केन्द्रीकृत्य वयम् आकाशं पश्यन्तः इति भावनया ग्रहचक्रस्य कक्ष्याक्रमस्य निर्माणं कृतवान् इति सूर्यसिद्धान्तकाले मयाचार्येण कृतम्। अतः एवं तत्र क्रमः उत्पन्नः। एतादृश भ्रमणपथम् आधारीकृत्य वस्तुतः राशीनाम् आधिपत्यं कल्पितमस्ति इति अत्यन्त अद्भुतस्य विषयः। एषः कदा आरब्धः इति वयं न जानीमः, किन्तु सौरयूथविषयः इदानीमेव वयं ज्ञातवन्तः। मोडर्न् सैन्टिस्ट् इति कथ्यमानाः आधुनिकशास्त्रज्ञाः इति अभिमानविजृम्भणं कुर्वन्तः वयं नवदशशतके एव वयं ज्ञातवन्तः। आर्यभटः पञ्चमशतकीयः, सूर्यसिद्धान्तकारः BC 6th नूറ്റാण्डमध्ये विद्यमानः, शताधिकवर्षाणां प्राक् विद्यमानः इति। अतः अस्माभिः अत्र ज्ञातव्यमस्ति, अस्माकं भ्रमणपथस्य यद् रूपमस्ति, यः क्रमः अस्ति, तदाधारीकृत्य राशिचक्रे आधिपत्यं कल्पितमस्ति। भानां नक्षत्राणाम् अधः किमस्ति? शनैश्चरः सुरगुरुः भौमः अर्कः शुक्रः बुधः इति क्रमः अस्ति। इदानीं पश्यतु किं भवति, विचारः कः, कुत्र अस्माकं दोषारोपणं कर्तुं शक्यते? शुक्रात्तरं बुधः अस्ति। एकत्रैव आधुनिकशास्त्रदृष्ट्या भेदः कुत्र अस्ति? सूर्यस्य समीपे बुधः अस्ति वा शुक्रः अस्ति वा इति एव संशयः।
अधिकांशः कालः सूर्यस्य समीपे शुक्रः एव भवति, बुधः न भवति। भवतः एतेषां ग्रहाणां भ्रमणं पश्यन्तु, अधिकांशः कालः एवमेव भवति। यदा कारणम् इदानीम् अत्रैव वयं पश्यामः, अत्र एतस्मिन् चक्रे शुक्रः इति चिन्तयतु, वस्तुतः तथा अत्र बुधः इति, बुधः अत्र भवति, इदानीं बुधः अत्र भवति, शुक्रः अत्र भवति चेत् राशित्रयाभ्यन्तरे भवति चेत् किं भवति? भूमितः कस्य सामीप्यं? बुधस्य सामीप्यम्। अवगतं वा? एतद् वयं न ज्ञातवन्तः इति कथं वक्तुं शक्नुमः? एतत् तत्त्वं वयं साक्षात् ज्ञातवन्तः इति कृत्वा एव वस्तुतः अस्माकम् एषः क्रमः। इदानीं पश्यतु, सूर्यः यत्र अस्ति, सूर्यस्य निकटवर्ती अस्ति बुधः, तस्य अनन्तरमेव, तस्मात् अनन्तरमेव शुक्रः वर्तते, ततः अनन्तरं कुजः, ततः अनन्तरं गुरुः, अन्ते शनिः, ततः उपरि नक्षत्रमण्डलम् इत्यस्ति। एषः क्रमः अस्माकं पूर्वजानां मनसि आसीत् इत्येव। आधिपत्यकल्पने, राशिमध्ये ग्रहाणाम् आधिपत्यकल्पने ते एतादृशश्रद्धया राश्याधिपत्यं कल्पितवन्तः। भिन्नमपि भवितुम् अर्हति इति तदर्थमेव अस्माकं कालहोराक्रमस्य निर्माणं कृतवन्तः। कालहोरा इत्युक्ते किमस्ति? एकदिनं 12 इति 24 कालहोराः भवन्ति। 24 कालहोरायाम् एकैकस्याः कालहोरायाः एकः ग्रहः अधिपः भवति। तत्र क्रमः कः अस्ति? अर्क, शुक्र, बुध, चन्द्र, मन्द, जीव, धरा, सुधा इति क्रमः। तत्रैव एषः भेदः भवति। अतः अस्माकं पूर्वजानां, ऋषीश्वराणां, ज्योतिष्कानां, दैवज्ञानां विचारः यः अस्ति, ते वर्षाणि यावत् कठिनतपः कृत्वा परीक्षण, निरीक्षण, विषकलन, संश्लेषणादिकं कृत्वा एतस्य निर्माणं कृतवन्तः इति कृत्वा ज्योतिषशास्त्रम् अत्यन्तं शास्त्रम्, अत्यन्तं युक्तियुक्तम् इति उक्त्वा अत्र वयं समापयामः। तदर्थम् अत्र एकमपि कार्यम् अस्माकम् अवगन्तव्यम्। एतत् सर्वं शास्त्रं किमर्थं वयम् अवगच्छामः? शास्त्रं किमर्थं? शास्त्रं शास्त्रनिमित्तं कदापि न भवति, अस्मन्निमित्तमस्ति, अस्माकं प्रयोजनाय भवेत्। ज्योतिषशास्त्रमपि तदर्थमेव। अतः आचार्यवराहमिहिरः लघुजातके वदति, यदुपजितम् अन्यजन्मनि शुभाशुभं तस्य कर्मणः पत्रीं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव। अन्धकारे एक वस्तु अस्ति, तस्य प्रकाशं दीपः एव अस्माकं मनसि आनयति। तद्वत् पूर्वजन्मार्जित कर्मफलस्य अन्धकारे विद्यमानस्य फलस्य ज्ञानम् इदानीं होराशास्त्रम् अथवा जातकशास्त्रम् अथवा ज्योतिषशास्त्रम् अस्मान् बोधयति इत्येव एतस्य शास्त्रस्य प्रसक्तिः। तद् केनापि निरास्तुं न शक्यते। धन्यवादः। Veramente